നമസ്തേ പ്രിയ പ്രേക്ഷകാः അത്ര ശ്രീമദ കല്യാണവർമ്മണ വിരചിതാത് സാരാവലി നാമ ഗ്രന്ഥാത് 18 അധ്യായാത് സമുദ്ധൃതഃ ചതുർദശതമ ശ്ലോകः അഹം ഭവതः പുരതः പഠാമി ഭവന്തः ശൃണ്വन्तु. ഏഷः യോഗः സുയോഗः न भवति. योगेऽस्मिन् असमीचीनत्वमेव द्रष्टुं शक्यते. भवन्तः श्लोकं पठन्तु. व्याधिभिररिभिर्ग्रस्तः स्थानभ्रष्टादिदुःखसन्तप्तः भ्रमति क्षुभिदः पुरुषः कुजार्किरविशुक्रशशितनयैः. अतः श्लोकस्य सारांशस्य वयं चर्चां कुर्मः. योगेऽस्मिन् जातः नरः व्याधिभिः अरिभिः च ग्रस्तः भवति. सः व्याधिभिः रोगैः अरिभिः शत्रुभिः च ग्रस्तः भवति. अतः एव अरिभिः रोगैश्च पीडितः भवति सः इत्यर्थः. पुनः सः स्थानभ्रष्टः भवति. सः स्वस्य स्थानात् भ्रष्टः भवति, परित्यक्तः भवति इत्यर्थः. पुनः सः नरः अतिदुःखसन्तप्तः भवति. सम्यक् सन्तप्तः दुःखेन सन्तप्तः भवति. सः दुःखेन अत्यन्तं सन्तप्तः भवति, सम्यक् तप्तः भवति इत्यर्थः. पुनः सः भ्रमति, अस्य भ्रमणशीलमस्ति, सः परिभ्रमणशीलः भवति, अडलः भवति इत्यर्थः. पुनः सः नरः क्षुभिदः पुरुषः भवति. सः क्षुभिदः भवति, कोपिष्ठः भवति. सः कोपालुः एव भूत्वा जनानां विरोधं सदा सम्पादयति. जनाः तं परित्यजन्ति इत्यर्थः. धन्यवादः.